ओम सह शीर्षा पुरखः सह त्रिपातासु मंगलम पुरखं मतावन सह महिमा तो जासा पुरसः पादुम अस्वः विश्वा भूतानि त्रिवाधुवेम उदेत पुरसम अजावय तम जगनः वृषिणा प्रसोम जात्रमगता मुखमासिद किं बाहो किमरोः पाद उच्यते ब्राह्मणो असमुखमासिद बाहो रजनं कृता वैश्यः शूद्रो अजायतं चंद्रमा मनसो जातः सखोः सुरजुम् अजायता श्रोतायं प्राणसः मुखागणिरजायतं नाभ्यायासे दन्त शीर्षणो घाः संव्रतते पदब्रह्म भूमि श्रोतायं न तथा लोका अकलपयनं नः यथा पुरखा हविषा देगवसन्तिः सप्तासन समिधा कृताः समर्पयाम्यह विश्वानि देव सवितर दुरितानि तनया शुभः मंगलस्नानं समर्पयामि गन्धद्वारं दुराधर्षां नित्यपुष्टं न करिष्यामीश्वरी सर्वभूतानां तामेहोपम्।